ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जलशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। तदोज तदोजसस्तद्यशसः स्थिता विमौ तदोजसस्तद्यशसस्थिता विभौ स्थिता तदो विमौ विमौ तदोजसस्तद्यश तद्ययश तद् यशः। तद्यश तद्यशसस्थिता विमौ। हम्म। हम्म। आवृथेति चित्ते कुरुते यदा यदा वृथेति चित्ते कुरुते यदा यदा वृथेति चित्ते कुरुते यदा यदा तनोति भानोः परिवेशकैतवात् तनोति भानोः परिवेशकैतवात् तनोति भानोः परिवेशकैतवात् तदा विधिः कुण्डलनां विधोरपि तदा विधिः कुण्डलनां विधोरपि तदा विधिः कुण्डलनां विधोरपि। हम्म। अत्र तदोजसः हम्म। आ, तद्यशसः स्थिताविमौ तौ वृथेति। इमौ स्थितौ इमौ। स्थितौ इमौ हम्म। आ, वृथेति वृथा चित्ते। इति। वृथा इति चित्ते कुरुते यदा यदा तनोति भानोः श- परिवेशकै परिवेशकैतवात् हम्म। आ, तदा विधिः कुण्डलनां विधोः अपि। क्रियापदद्वयं स्तः क्रियापदद्वयमस्ति। कुरुते तदनन्तरं तनोति। हम्म। कुरुते इमौ कुरुते इमौ चित्ते कुरुते। चित्ते कुरुते यदा यदा चित्ते कुरुते। यदा यदा चित्ते कुरुते। चिन्तयति इत्यर्थः। चित्ते कुरुते इत्यस्य चिन्तयति इत्यर्थः। यदा अस्तु। यदा चिन्तयति किमिति चिन्तयति। आम्, तत् तद् वृथा वृ- इति चिन्तयति। वृथा इति चिन्तयति। अस्तु। यदा यदा वृथा इति चिन्तयति। कौ वृथा इति चिन्तयति। इमौ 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 वृथा इति चिन्तयति। कस्यां स्थितायां कस्यां नाम कस्यां नाम स्थितायां कस्य स्थितायां। तद्यशसः तदोजसः तदोजसः तद्यशसः स्थितायां इमौ वृथा इति यदा यदा चित्ते कुरुते कः करोति सः कः कः चित्ते कुरुते। नलः वा? हम्म। विधिः। विधिः अस्तु। जातमेकं नाम विधिः तदोजसः तद्दिशसः स्थितौ सत्याम् इमौ वृथा इति यदा यदा चित्ते कुरुते जातं तदा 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 यदा यदा इत्यागतमित्यतः तदा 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 तनोति।
कां तनोति? हितवात् कुण्डलनां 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 तनोति। तनोति। अ, कयोः कस्य? विधोः पुनः विधोः कस्यापि? भानोः भानोः विधोः अपि विधोः कुण्डलनां करोति, तनोति। कस्मात्? परिवेशन परिवेशकैतवात्। परिवेशकैतवात्। तर्हि विधिः तदोजसः तद्यशसः स्थितौ सत्याम् इमौ इमौ वृथे इति यदा यदा चित्ते कुरुते तदा तदा परिवेशकैतवात् भानोः विधोः अपि कुण्डलनां तनोति। विधिः तदोजसः तद्यशसः स्थितौ आम्, इमौ इमौ वृथा इति। इमौ वृथा इति हम्म, स्थितौ सति वा तौ नो, सत्याम्। स्थितौ सत्याम् आ, इमौ वृथा इति चित्ते कुरुते हम्म, आ, तदा तदा हम्म, आ, किम् अत्र कुण्डलनां हम्म। कुण्डलनां तदा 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 भानोः तदा भानो परिवेशकैतवात्। परिवेशकैतवात् हम्म, आ, भानोः विधोः अपि हम्म, आम्, कुण्डलनां हम्म, तनोति। हम्म। अ, अत्र किं वदति इत्युक्तौ इट्स् अबौट् ब्राकेटिङ्ग्। हम्म, कुण्डलनं कुण्डलना नाम ब्राकेट्। सो नार्मलि न कथम् इदानीं यदा किञ्चित् लिखामः, सो वेन् विल् वी एक्चुअली पुट् थिङ्ग्स् इन् ब्राकेट्? आ, इत्युक्ते यदा आ, अ- अ- लेखनं ए- कुर्मः। इतोपि एकं विषयं वक्तव्यम् इति यदा चिन्तयामः किन्तु नाम तत्र नाम स्थल तत्र किमपि लिखामः, मध्ये कुण्डलितग्रन्थः इति भवति। नाम शास्त्रग्रन्थेषु कुण्डलितोऽयं ग्रन्थः इति उच्यते। हम्म, कुण्डलितः इत्यस्य अभिप्रायः कः इत्युक्तौ एडिशनल् इन्फर्मेशन् एण्ड् नाट् आफ् सिग्निफिकेन्स् इत्यपि अर्थः। इदानीम् हम्म, अत्र इदम् अत्यन्तं मुख्यमिति न इत्यस्मिन् अर्थे अपि उच्यते खलु। नाम इट्स् आल् आम् एक्स्ट्रा। एक्स्ट्रा इत्यस्य अभिप्रायः कः? इवन् इफ् द कुण्डलितग्रन्थः यदि नास्ति चेदपि तत्र अर्थः अवगम्यते। So you can हम्म, understand the text. So it is only providing you some extra information. So therefore अयम् अभिप्रायः कुण्डलनस्य यदा लेखनं कुर्मः तदा कुण्डलितग्रन्थस्य कः का स्थितिः, तादृशी स्थितिः सूर्यस्य चन्द्रस्य च अस्ति इति प्रकृते। तत् किमर्थम् इति चेत् तदोजसः नाम तस्य नलस्य ओजः। ओजः नाम किं? प्रतापः। तापः एवं तद्यशसः नलस्य यः यशः नाम कीर्तिः अस्ति, तस्य उभयस्यापि स्थितौ सत्यां नाम प्रतापकीर्त्योः नलस्य प्रतापः एवं कीर्तिः एव प्रकाशः प्रकाशितः अस्ति, नाम अद्यन्तं प्रज्वलितमस्ति। तद्वयस्य स्थिते सति नाम कीर्तेः प्रतापस्य च नलस्य च प्रतापस्य च स्थितौ सत्याम् इमौ वृथा सूर्यः चन्द्रश्च सूर्याचन्द्रमसौ वृथा इति यदा यदा विधिः नाम कः? ब्रह्मा, सृष्टिकर्ता। सृष्टिकर्ता ब्रह्मा चित्ते कुरुते यदा यदा सः मनसि चिन्तयति, नाम वृथा इति चिन्तयति। हा? सूर्याचन्द्रमसोः प्रयोजनं नास्ति। नलस्य प्रतापस्य कीर्तेश्च सत्यां तस्य तयोः किं प्रकाशस्य का आवश्यकता? यदा अवगतम् अस्य कीर्त्या प्रतापेनैव लोकः सर्वोऽपि किं प्रकाशितः भवति, पुनः अनयोः प्रयोजनं किम्?
अतः अनयोः किमपि प्रयोजनं नास्ति, वृथा इमौ इति यदा यदा सः मनसि चिन्तयति, सः इदानीं सः सृष्टिकर्ता खलु, तस्य एतादृशस्य चिन्तनस्य फलं किम् इत्युक्तौ परिवेशः। नाम यदा सूर्यस्य एवं चन्द्रस्य च प्रकाशः निस्सरति, तदा एकः मण्डलः तत्र भवति। मण्डलः नाम रेस्, सो देर् विल् बि, तत्र अवगम्यते खलु, नाम प्रकाशः यदा आगच्छति, सूर्यकिरणानां वा चन्द्रकिरणानां वा प्रकाशः यदा भवति, तदा वर्तुलाकारेण सूर्यस्य चन्द्रस्य परितः एकः वर्तुलाकारेण एका रेखा दृश्यते आम्। खलु। ह? तदेकं दृश्यते खलु। तद् व्याजेन परिवेशः नाम परिधिः, सः वर्तुलाकारमण्डलं, तत् कैतवात् नाम मिषेण, मिषः नाम ज्ञायते वा? न व्याजेन, न चेत्। व्याजा नाम ఆ, ఆ, నెపం అని అంటారు కదా మనకి, ఆ నెపంతో అంటే ఈజ్ ఆ. యాక్చువల్లీ ఇదం కిం. సో ఇట్ సీమ్స్ టు బి యాజ్ ఇఫ్ ఇట్ ఈస్ బీన్ క్రియేటెడ్, ఇట్ ఈస్ పార్ట్ ఆఫ్ ది క్రియేషన్, బట్ ఇట్ ఈస్ యాక్చువల్లీ ది మిరాజ్ రిఫ్లెక్షన్, వా? ది రిఫ్లెక్షన్ ఆ. ఆఫ్ బ్రహ్మాస్ ఐడియా ఆఫ్ దీస్ బోత్ బీయింగ్ అన్ఇంపార్టెంట్. ఉమ్. అవగతం. యాక్చువల్లీ Brahma is communicating to the cosmos that when Nala is there, there is no need of Surya or Chandra. By creating another circle of rays around Surya and Chandra, Parivesha ఉమ్. Kaitavat, Nama Paridhi Vyajena Bhanoho विधोरपि, नाम विधुः नाम कः? चन्द्रः। भानुः नाम सूर्यः। సూర్య. सूर्यस्य चन्द्रस्य च कुण्डलनां करोति। कुण्डलनं नाम किं? ब्राकेट्, अतिरिक्तता सूचक चिह्न विशेषः। ఉమ్. అవగతం. कुण्डलनां करोति, तनोति, नाम करोति इत्यर्थः। ఉమ్. तथा च अधिक अक्षरवर्जनार्थं यथा वा लेखनावसरे कुण्डलन चिह्नं क्रियते, अधिकविषयस्य किं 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 द्योतनार्थं यथा वा ఆ. कुण्डलं नाम ब्राकेट् क्रियते, तद्वत् अत्र जगत्सृष्टा अपि सूर्यस्य चन्द्रस्य च परितः कुण्डलन चिह्न सदृश परिवेशः, परिधिः सः अपि निर्माति। అవగతం. हम्म। अत्र अत्र क क परिवेशः इत्युक्ते तत्र परिधिः। परिधिः. అంటే ఆ బార్డర్ అన్నట్టు. ఆ, ఆ. ఉపసూర్యకమండలే. ఆ. ఉపసూర్యకం అంటే సూర్యుడికి దగ్గరగా ఉన్నటువంటి ఏదైతే ఈ తేజోరాశి మండలం, ఉమ్. లైట్ యొక్క ఏదైతే ఇది ఉన్నదో, అది దట్ ఇస్ పరిధి ఆర్ పరివేశ. तर्हि परिवेशः एव छत्रमिति कथम् इति? किं किं? परिवेशकैतवं खलु उच्यते, हा, तर्हि कैतवम् इत्यस्य किं प्रयोजनं तर्हि? नाम कैतवं कैतवम् नाम इति व्याजः इत्यर्थः, नाम छत्रमिति अर्थः। छत्रं नाम किं करोति? छत्रम् आच्छादयति खलु। एवम्। आच्छादनं नाम किम् इत्युक्तौ, वस्तु छत्रं किम् आच्छादयति इत्युक्तौ वास्तविक अभिप्रायम् आच्छादयति। नाम वस्तुगत्या छत्रस्य अधः यदस्ति तन्न प्रकटयति खलु बहिः। एवं नाम अभिभवति इति। अभिभवति। किम् अभिभवति? प्रकृते किम् अभिभावः? परिवेशः एव अभिभावकः। नाम एवं। परिवेशः एव अभिभावकः। कस्य अभिभावकः? वृथा इति चिन्तनस्य अभिभावकः। एवं नाम विधो किं विधोः
वृथा सूर्याचन्द्रमसौ वृथा इति यत् चिन्तनमस्ति तस्य आच्छादनम् इदं परिवेशः करोति। एवम्। अवगतम्? अवगतम्। अन्यत् अस्ति अत्र हम्म, सतीसप्तमी अस्ति खलु स्थितौ हम्म, सत्याम् इति हम्म। तत्र यदा यदा इति पुनः किमर्थम् आगच्छति इत्युक्ते तत्र भवति खलु न न, इट् इस् स्थितौ assumed खलु। सत्याम् इति भिन्नं, यदा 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 स्थितौ सत्याम् इति खलु। आम् whenever he thinks about this, at that time parivesha is being created. अस्तु अस्तु अनन्तरम् इदम् एकमपि अस्ति यत् कदाचित् पादपूरणार्थमपि अपेक्षितं भवेत्, कदाचित् किं टु add some beauty. अस्तु तदोजसः आ, आम्, ओजः, अत्र किमपि किमपि कर्मधार किं बहुव्रीहिर्नास्ति, तस्य नलस्य ओजः तस्य ओजः तदोजः तदोजः तस्य तदोजसः। तस्य तदोजसः आ, तद्यशसः तस्य यशः हम्म, तद्यशः तद्यशसः हम्म। आम्, परिवेशकैतवात्। आ, आ, कैतवः इत्युक्ते आच्छादनम् यत् आच्छादनं करोति आच्छादनम्। तत् आम्, परिवेशस्य हा, कैतवः परिवेशः एव कैतवं नाम आच्छादनं नाम परिवेशः नाम परिधिः परिधिः एव तत्र व्याजः व्याजः नाम किम्, इट्स् जस्ट् a cause to kim for the sake of the cause నామ. సో ఇప్పుడు నువ్వు ఎట్లాంటిదంటే అసలుకి నీకు మనసులో ఒకటి ఉంటుంది కానీ బయటకు ఇంకోటి చెప్తావు. ఉమ్, ఈ కప్పి పుచ్చటం ఉంది కదా, ఆ కప్పి పుచ్చటాన్ని ప్రకృతి కైతవం అంటారు. అర్థమైంది. దేంతో కప్పిపుచ్చుతున్నాడు, ఏది ఇక్కడ కప్పిపుచ్చే విషయము అంటే దేనితో కప్పిపుచ్చుతున్నాడు, ఈ పరిధి పరివేషం అనే దాంతో కప్పిపుచ్చుతున్నాడు. కాబట్టి అదే కప్పేది అంటే ఏంటి, తన యొక్క భావాన్ని తెలియజేయకుండా ఉంచేది అని అర్థం. తన యొక్క భావం ఏంటి, ఉమ్, బ్రహ్మదేవుడి యొక్క భావన ఏంటి, ఈ రెండు అనవసరం అనే భావన. ఈ భావనని ఆయన దేనితో కప్పిపుచ్చుతున్నట్ట, ఆ పరివేషంతో కప్పిపుచ్చుతున్నట్టు. అందుకని పరివేషేణ పరివేష ఏవ కైతవ పరివేష కైతవ ఆ, కైతవం. పరివే परिवेशः एव कैतवः कैतवम् ఉమ్, పరివేష కైతవం परिवेशकैतव తస్మాత్. कैतवं तस्मात् परिवेशकैतवात् अस्तु అంతే. శ్లోకం पुनर्वदन् ఒకసారి చెప్పేసి. ततोजसस्तद्यशसस्थितौ स्थिताविमौ वृथेति चित्ते कुरुते यदा यदा तनोति भानोः परिवेशकैतवात् तदा विधिः कुण्डलनां विधोरपि